चतुर्दश वर्षस्यान्ततामशतानितो दशाष्टब्रह्मवेत्तां लिङ्गविकान्तशतो चतुर्विंशतिवाराहम् एकाशीतिसहस्रकां स्कान्दं शतुर्धा जगन्मानन्दसुकीर्तितां गौरवं चतुस्साख्यातम् आसं तत् चतुर्दश एकोनविंशत्समुत्पन्नं ब्रह्माण्डं द्वादशनितो एवं पुराणसङ्गः चतुर्लक्षोत्तरार्धः अष्टादशाधिकसहस्रं श्रीभागवतमिष्यते इदं भगवता पूर्वं ब्रह्मणे नमोपदे सुताय भाविताय कारुण्यात् सम्प्रकाशिताम् आदिमध्यमसानि शिवरागाख्यानसहितां हरिलघुतां प्रातं नृतानन्दसंसरां सर्ववेदान्तसारं ब्रह्मात्मैकलक्षणां वस्तुद्वितीयं तनिष्ठं कैवल्यैकं प्रयोजनं पृष्ठपद्यां पौर्णमास्यां हेमस्यां समृतां ददाति यो भागवतं स याति परमां गतिं राजन्ते तावदन्यानि पुराणानि सुताङ्गणे यावन्नदुषित् साक्षात् श्रीमद्भागवतं परं सर्ववेदान्तसारं श्रीभागवतमिष्यते तद्रसामस्तुतस्य नान्यत्र सार्जमुचे निन्दगानां यथा गङ्गा देवानाम् अच्युतो यथा वैष्णवानां यथा शतपुराणानां तथा क्षेत्राणां च सर्वेषां यथाकाशोत्तमः तथा पुराणप्रातानां श्रीमद्भागवतं द्विजाः श्रीमद्भागवतं पुराणमलं यद्वैष्णवानां प्रियं यस्मिन् पारमासनिगमनं ज्ञानं परं गीयते यत्र ज्ञानरागभक्तसहितं नैष्कर्ममाविष्कृतं तच्छृण्वन् विपणं यजारणो भक्त्या मुच्येन्दरः कस्मै यदिवासतोऽयमतुलो ज्ञानप्रदीपात्पुरा तद्रूपिणी च नारदाय मुनये कृष्णाय तद्रूपिणां योगीन्द्राय तथात्मना भगवद्राताय कारुण्यत तत्शुद्धं विमलम् अशोकमृतं सत्यं परं धीमहि नमस्तस्मै भगवते वासुदेवाय साक्षिणे यैदं कृपया तस्मै व्यासशिक्षे मोक्षवे योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसारसर्पदष्टं यो विष्णुराततमोऽनुजत् कृष्णातमोऽनुजत् श्रीगुरुदेवश्लोक शांतो भवे भवे था भक्ति भवे भवे